ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां नमस्सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र स्वरप्रकरणे समासस्वरप्रकरणं पठन्तः स्मः। समासस्वरप्रकरणस्य अस्माकं क्रमे तत्र 12 पाठः गतपाठः प्रवृत्तः। अस्मिन् 12 पाठे सर्वादौ वयं सूत्रं पठितवन्तः गोबिडालसिंहसैन्धवेषूपमाने इति। ततः तत्र नाम एतेषु परतः उपमानवाचिषु परतः पूर्वपदस्य आद्युदात्तता भवति इति। ततः धान्यगवः गोबिडालः तृणसिंहः सक्तुसैन्धवः इमानि उदाहरणानि साधितानि। धान्यं गौः इवेति विग्रहः तत्र धान्यगवः इत्यस्य कृतः व्याघ्रातिः। अन्येषामपि विग्रहाः दृष्टाः, समासविधानं दृष्टं, स्वरव्यवस्था च कृता। ततः गवाकृत्या सन्निवेशितं धान्यं धान्यगवशब्देन उच्यते इति उक्तम्। ततश्च उपमाने किं परमसिंहः इति प्रकृते उपमानवाचकत्वं पूर्वपदं नास्ति इति कृत्वा अत्र आदिस्वरः न भवति। ततः अके जीविकार्थे इति सूत्रं पठितं। तत्र जीविकार्थवाचिनि समासे अकप्रत्ययान्ते उत्तरपदे पूर्वपदस्य आद्युदात्तता भवति इति सूत्रस्य अर्थः दृष्टः। अत्र दन्तलेखकः यस्य दन्तलेखकेन आजीविका नित्यं क्रीडा इति समासः। अके किं रमणीयकर्ता जीविकार्थे किम् इक्षुभक्षिकां मे धारयसि उदाहरणानि इमानि दृष्टानि। ततः प्राचां क्रीडायाम् इति अग्रिमं सूत्रं पठितं। प्राग्देशिवाचिनां या क्रीडा तद्वाचिनि समासे अकप्रत्ययान्ते परे पूर्वम् आद्युदात्तं स्यात् इति अर्थः दृष्टः। उद्दालपुष्पभञ्जिका संज्ञायामिति अणुल् प्राचां किं जीवपुत्रप्रचायिका इयमुदीचां क्रीडायां किं तव पुष्पप्रचायिका पर्याये अणुचु इति अत्र तत्र उदाहरणानि प्रत्युदाहरणानि च दृष्टानि। ततः अणिनियुक्ते इति अग्रिमं सूत्रं पठितम्। अण्णन्ते परे नियुक्तवाचिनि समासे पूर्वम् आद्युदात्तं छत्रधारः। नियुक्ते किं काण्डलावः इति दलकृत्यं दृष्टं। ततः शिल्पिनि चाक्रियः इति पठितं। शिल्पिवाचिनि समासे अण्णन्ते परे पूर्वमाद्युदात्तं सः चेत् अणक्रियः परो न भवति। तन्तुवायः शिल्पिनि किं काण्डलावः अक्रियः किं कुम्भकारः इमानि उदाहरणानि प्रत्युदाहरणानि च विचारितानि। ततः संज्ञायां च अण्णन्ते परे इति तस्य शेषपूर्णेन सूत्रार्थः दृष्टः। संज्ञायां विषये अण्णन्ते उत्तरपदे पूर्वपदमाद्युदात्तं स्यात् स चेद् अणक्रियो न भवति इति तत्र सूत्रस्य अर्थः दृष्टः। ततः तत्र तन्तुवायो नाम कृमिः अक्रियः इत्येव रथकारो नाम ब्राह्मणः इति च प्रत्युदाहरणं दृष्टं। ततः
गोतन्ति यवं पाले इति अग्रिमं सूत्रं पठितम्। गोतन्ति यवशब्दाः आद्युदात्ताः स्युः पालशब्दे परे इति अर्थः दृष्टः। गोपालः, तन्तिपालः, यवपालः इमानि उदाहरणानि दृष्टानि। अनियुक्तार्थः योगः नाम इदं सूत्रम् आरभ्यते अयुक्तार्थत्वाय। ततः गो इति किं, वत्सपालः, पाले इति किं, गोरक्षः, एतद् दलकृत्यमपि दृष्टं। ततः अग्रिमं सूत्रं पठितं णिनि इति खलु। तत्र णिन्नन्ते उत्तरपदे पूर्वम् आद्युदात्तमिति अर्थः सूत्रस्य दृष्टः। पुष्पहारी इति सूत्रं साधितं। ततः उपमानं शब्दार्थप्रकृतावेव इति तत्र अग्रिमं सूत्रम् अस्माभिः पठितम्। उपमानवाचि पूर्वपदं णिन्यन्ते परे आद्युदात्तम् उष्ट्रक्रोशी इति उदाहरणं दृष्टं। ततः तत्र उक्तम् उष्टक्रोशी इत्येकं ध्वाङ्क्षरापि इति च अपरं। ततः उक्तम् उपमानग्रहणस्य पूर्वयोगस्य च विषयविभागार्थं। ततः शब्दार्थप्रकृतौ किं, वृकवञ्ची, प्रकृतिग्रहणं किं, प्रकृतिरेव यत्रोपसर्गनिरपेक्षा शब्दार्था तत्रैव यथा स्यात् इहमाभूत् गर्दभोच्चारी इति तत्र दलकृत्यम् अपि विचारितं। ततः अग्रिमं सूत्रम् अस्माभिः पठितं युक्तारोह्यादयश्च। युक्तारोह्यादिगणपठिताः शब्दाः अद्युदात्ताः भवन्ति। युक्तारोह्यादिगणे ये शब्दाः भवन्ति ते चापि अत्र अस्माभिः पठिताः। तत्र युक्तारोही, आगतयोधी, क्षीरहोता इमानि उदाहरणानि दृष्टानि। तदनन्तरं सूत्रं पठितं दीर्घकाशतुषभ्राष्ट्रवटञ्जे इति। तत्र दीर्घान्तं पूर्वपदं काशादीनां च पूर्वपदानि आद्युदात्तानि भवन्ति कदा ज इति शब्दे परतः अथवा ज इति उत्तरपदत्वे परतः। सम्यक्। कुटीजः, काशजः, तुषजः, भ्राष्ट्रजः, वटजः इति इमानि उदाहरणानि आद्युदात्तस्वरयुक्तानि अत्र दृष्टानि। ततः तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थं दृष्टाः। युक्तारोह्यादयः समासाः आद्यदात्ताः इति जातमस्ति। तत्र व्याख्यायां परिष्करणं कर्तव्यम्। अस्तु। युक्तारोहीत्यादि अत्र णिनीत्येव सिद्धे पूर्वोत्तरपदनियमार्थं सूत्रम्। ततश्च यत्र युक्तादीन्येव पूर्वपदानि आरोह्यादीन्येव उत्तरपदानि तत्रैव यथा स्यादित्यर्थः। क्षीरहोतेति याजकादित्वात् षष्ठीसमासोऽयं। समासस्वरापवादे कृत्स्वरे प्राप्ते तदपवादे मन्तिन्निति तदपवादोऽयम्। दीर्घकाश दीर्घान्तं पूर्वपदं काशादीनि च पूर्वपदानि आद्युदात्तानि स्युः जे उत्तरपदे इति तत्र अस्य सूत्रस्य अर्थः अस्माभिः नाम इति एतावत्पर्यन्तः व्याख्याभागः अस्माभिः गते पाठे पठितः। अयम् अस्माकं क्रमे 12 पाठः समासस्वरप्रकरणस्य प्रवृत्तः अभूत्। अधुना तावत् समासस्वरप्रकरणस्य अस्माकं क्रमे 13 पाठः आरब्धः भवति। अग्रिमं सूत्रं पठनीयं वर्तते। व्याख्याता तु अग्रिमसूत्रे पठितस्य उदाहरणस्य विषये चर्चां कुर्वन्नस्ति। वयं तावत् मूले विद्यमानं सूत्रं पठामः। सूत्रं भवति एवम् अन्त्यात् पूर्वं बह्वचः इति। तत्र अन्त्यात् इति पञ्चमी विभक्तेः एकवचनान्तं भवति। पूर्वम् इति प्रथमान्तं भवति। बह्वचः इति षष्ठी विभक्तेः एकवचनान्तं पदं भवति। सम्यक्। ततः तत्र दीर्घकाशतुषभ्राष्ट्रवटञ्जे इत्यतः जे इति अनुवर्तते। अपि च
प्रकृते आदिरुदात्तः इत्यतः उदात्तः इत्यनुवर्तते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः पूर्वपदम् इति च अनुवर्तते। सूत्रार्थः द्रष्टव्यः। तत्रोक्तं मूले बह्वचः पूर्वस्य अन्त्यात् पूर्वपदम् उदात्तं जे उत्तरपदे। नाम आदिरुदात्तः इति अधिकारः अस्ति, तथापि नाम ततः उदात्तः इत्येव अत्र सम्बध्यते, यतः अत्र आदेः स्वरविधानं नास्ति। प्रकृते पूर्वपदे यः अन्त्यः वर्तते तस्मात् किमुक्तं बह्वचः पूर्वस्य अन्त्यात् पूर्वपदम् इति पदग्रहणमपि कृतं खलु। तत्र वस्तुतः सूत्रार्थं यदि पश्यामः तर्हि किमुच्यते, बह्वचः पूर्वस्य अन्त्यात् पूर्वपदम् उदात्तं। पूर्वस्य यद् अन्त्यं वर्तते तस्मात् यत् पूर्वपदं वर्तते तस्य उदात्तं भवेत् इति अर्थः लभ्यते। एवं चेत् अस्तु, उदाहरणं पश्यामः। उपसरजः इति अस्ति। उपसरजः व्याख्याता कथयति, स्त्रीगवादिषु पुंसां गर्भाधानाय प्रथमम् उपसरणम् उपसरः। सम्यक्। स्त्रीगवादिषु इति एकमेव पदमस्ति। स्त्रीषु वा गवादिषु वा पुंसां पुरुषाणाम् एवं खलु। गर्भाधानाय प्रथमम् उपसरणं नाम प्रथमतया उपसरणं यत् क्रियते तत् उपसरः इत्युच्यते। प्रजने सर्तेः इति अपू। तर्हि उपसरात् जातः एवं खलु। तर्हि तत्र उपसर इति उपपदे सति जनधातोः प्रजने सर्तेः इत्यनेन अप् इति प्रत्ययः भवति। ततः जन् इत्यत्र टेः लोपः उपसरज। व्याख्याता कथयति, प्रजने सर्तेः इति अप् तत्र जातः उपसरजः एवमेव। तर्हि प्रकृते उपसर इति पूर्वपदत्वं भजते, ततः जः इति उत्तरपदत्वं प्रकृते वर्तते। अतः इदानीं नाम अन्त्यात् पूर्वं बह्वचः इत्यनेन पूर्वपदस्य अन्त्यः अच् कः वर्तते, उपसर इत्यत्र रेफात् परतः अकारः। ततः पूर्वं विद्यमानः सकारात् परतः यः अकारः सः उदात्तः भवति। सम्यक्। ततः अनुदात्तं पदमेकमर्जम् इति शेषनिघातः। ततः तत्र उदात्तादनुदात्तस्य स्वरितः इत्यनेन स्वरितविधानम्, अपि च स्वरितात् संहितायाम् अनुदात्तानाम् इत्यनेन एकश्रुतिः भवति इति चिन्तयामि अहम्। यतः बह्वचः पूर्वस्य अन्त्यात् पूर्वपदं, वस्तुतः यदि सूत्रार्थस्य अत्र सङ्गतिं कुर्मः तर्हि बह्वचः पूर्वस्य, तर्हि उपसरज इत्यत्र उपसर इति पूर्वम् उच्यते खलु। अन्त्यात् पूर्वस्य, तर्हि अन्त्यः तत्र सकारात् रेफात् परतः अकारः एव खलु। अन्त्यात् पूर्वपदं यदि अत्र अन्त्यात् पूर्वपदमिति उच्येत तर्हि तु नाम तत्रापि यदि नाम पूर्वपदेपि यदि पदविभागः क्रियेत, उप इति एकं पदं सर इति अपरं पदं, तर्हि अन्त्यात् पूर्वं पदं नाम अन्त्यात् पूर्वपदं तत्र तु तर्हि अव्यवहितपूर्वपदत्वं न सम्भवति, यतः रेफात् परतः यः अकारः तस्मात् पूर्वं तु रेफः अस्ति एवं खलु। अपि च नाम स्वरविधौ व्यञ्जनम् अविद्यमानवत् इति यदि उच्यते तर्हि अपि प्रकृते सकारोत्तरवर्ती अकारः एव पूर्वत्वेन लभ्यते खलु। उप इति यत् पूर्वपदं वर्तते तस्य तु अत्र लाभः न भवति। अतः पूर्वम् नाम पूर्वपदम् उदात्तमिति वक्तव्यस्य अपेक्षा अस्ति वा
सूत्रार्थः बह्वचः पूर्वस्य अन्त्यात् पूर्वम् उदात्तं जेप् उत्तरपदे इति वक्तव्ये सति तत्र अपेक्षित तत्र लक्ष्यसिद्धिर्न जायते वा इति चिन्तनीयम् अत्र स्यात् इति अहं चिन्तयामि। अस्तु, अग्रिमम् उदाहरणं पश्यामश्चेत् आमलकीजः इति अस्ति। तत्र एवम् आमलकी ज इति अनयोः नाम आमलक्याः जातः इति एतादृशविग्रहे आमलकी ज इत्यवस्थायाम् अत्रापि नाम पूर्वपद नाम समासस्य इति अन्तोदात्तस्वरता प्राप्ता भवति। अथवा व्याख्याता कथयति दीर्घकाश तुषभ्राष्ट्रवटञ्जे इति बाधित्वा परत्वादयं स्वरः, तस्यापि बाधः अत्र भवति। यथा आमलकी इति दीर्घान्ततां भजते खलु कुटीजः इतिवत्। अतः जे परतः प्रकृते तदेव पूर्वपदस्य आदिरुदात्तता प्राप्ता, परन्तु एतेन पूर्वपदस्य यः अन्त्यः वर्तते तस्मात् यः पूर्वः वर्तते वस्तुतः उपोत्तमभूतः सः, उपोत्तमं पठितं खलु पूर्वस्मात्, तादृशः सः। अतः आमलकीजः इत्यत्र लकारात् परतः विद्यमानः यः अकारः वर्तते सः उदात्तः भवति। ततः तत्र अनुदात्तं पदमेकवर्जम् इति उदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इति एकश्रुतिः च भवति। सम्यक्। अग्रे किं कथयति मूले बह्वचः किं दग्धजानि तृणानि, दग्धा जातानि, दग्धज अत्र ज इति उत्तरपदे परतः दग्ध इति बहुवचकत्वं न भजते। सः तु तत्र द्व्यच्चिकः एव वर्तते, तत्र द्वौ एव अचौ स्तः इति भावः। समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। ग्रामे, मूले यदि सूत्रं पश्यामः तर्हि समग्रं सूत्रम् एवं भवति। ग्रामे निवसन्तः इति। ग्रामे इति सप्तमी विभक्तेः एकवचनान्तं भवति। अनिवसन्तः, अनिवसन्तः सम्यक्। एतत् प्रथमाविभक्तेः बहुवचनान्तं भवति। न निवसन्तः अनिवसन्तः। बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः पूर्वपदमित्यनुवर्तते। आदिरुदात्तः इति अधिकारः च प्रकृते सम्पद्यते। तत्र मूले किं कथयति? ग्रामे परे पूर्वपदम् उदात्तं शेषपूर्णेन सूत्रार्थं कथयति। नाम अनिवसन्तः इति न कथयति, तद् दलकृत्य तस्य विषयं स्पष्टीकरिष्यति। व्याख्याता कथयति सूत्रे निवसत्यस्मिन् इति नीपूर्वाद् वसेः नृ वसि वहि भासि साधिगडि मण्डि निनन्दिभ्यश्च इति झच् प्रत्ययः वर्तते खलु। नाम निवसत्यस्मिन् इति अर्थे नीपूर्वात् वस् धातोः खलु इति अस्ति विशेषः। तर्हि झचि सति तत्र तस्य झोन्तः इत्यनेन अन्तादेशः भवति। निवसन्त अकारान्तः एव अयं शब्दः वर्तते एकवचनान्ते। बहुवचनान्तता तु अस्य नास्ति। यतः झचः अकारः अपि अवशिष्यते खलु, सः अत्र अन्ते वर्तते। अस्तु, तर्हि कः सूत्रार्थः स्पष्टः एव खलु। ग्रामे परे पूर्वपदम् उदात्तं, झचः चित्वात् अन्तोदात्तता नाम चितः इत्यनेन चिदन्तस्वरः प्राप्तः भवति वा इति। तदर्थम् अयं विशेषः व्याख्यात्रा उक्तः वा इति द्रष्टव्यं। ततः मल्लग्राम इति उदाहरणमस्ति खलु। ततः पूर्वं किमुक्तवान् मूले?
तच्चेन्निवसद्वाचि न। एवमेवमेव तत्र मम पुस्तके पूर्णविरामः इति स्थापितः वर्तते, तस्य स्थाने अर्धविरामः भवति चेत् तर्हि भ्रान्तिः न जायते। सूत्रार्थे ग्रामे पूर्वपदम् उदात्तं सम्यक्, नाम ग्राम इति शब्दे परतः पूर्वपदम् उदात्तं तच्चेत् निवसद्वाचि न, नाम ग्रामशब्दः सः निवसद्वाची न भवेत् इति अर्थो वा, अथवा समस्तपदं निवसद्वाची न भवेत् इति। सत्यं, ग्रामशब्दः यः वर्तते सः निवसन्तवाची न भवेत् इति। निवसद्वाची इति व्याख्यायां तु शत्रन्ततया दृश्यते, निवसद्वाची इति। अस्तु, ततः उदाहरणं, ततः पूर्वं कथयति किं, ग्रामशब्दोऽत्र समूहवाची, समूहवाचकः ग्रामशब्दः वर्तते। ततः पूर्वं मल्लग्राम इति उदाहरणमपि साधितं खलु। षष्ठीसमासः भवति, समासान्तोदात्तता प्राप्ता भवति, परन्तु प्रकृतसूत्रेण पूर्वपदस्य आदिरुदात्तः भवति। मकारात् परतः यः अकारः अस्ति सः उदात्तः भवति। ततः अनुदात्तं पदमेकवर्जम्, उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इति शेषनिघातादिः पूर्वदेव भवति। ततः ग्रामे परे इत्युक्तं खलु। तर्हि अग्रे किं कथयति, देवस्वामिकः इति अस्ति। ततः पूर्वं किमुक्तवान्, ग्रामशब्दोऽत्र समूहवाची। अस्तु, देवग्रामः, अग्रिमम् उदाहरणं देवग्रामः। तर्हि देवानां ग्रामः, अत्रापि प्रकृतसूत्रेण पूर्वपदस्य आदिरुदात्तः भवति, अतः ततः नाम दकारात् परतः एकारः उदात्तः तिष्ठति। ततः अनुदात्तं पदमेकवर्जम्, उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इति तत्र शेषनिघातादिकं यथा पूर्वं ज्ञातव्यम्। देवग्रामः, देवस्वामिकः इति अर्थः उक्तः वा इति भाति, यतः इदम् उदाहरणं तु भवितुं नार्हति। नाम देवाः स्वामिनः वर्तन्ते यस्य ग्रामस्य, तादृशः अयं देवग्रामः अथवा सः अस्य देवग्राम इति शब्दस्य अर्थो भवति इति भावः। समीचीनं। ग्रामशब्दोऽत्र, अस्तु, अग्रे किं कथयति, अनिवसन्तः किं, दाक्षिग्रामः, सम्यक् इत्यस्ति। दाक्षयो निवसन्ति अस्मिन् इति उच्यते इति अस्ति। अतः प्रकृते तु निवासार्थः गम्यमानः भवति, अतः अत्र आद्युदात्तता न भवति, परन्तु समासस्य इति अन्तोदात्ततैव भवति इति भावः। दाक्षिणां निवासः, दाक्षिनिवासः, समीचीनम् इति एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रं पठामः। सूत्रं भवति घोषादिषु च इति। घोषादिषु इति सप्तमी विभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। आदिरुदात्तः इति अत्र सम्बध्यते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः पूर्वपदम् इति च प्रकृते सम्बध्यते। समीचीनं। ततः सूत्रस्य अर्थः द्रष्टव्यः। व्याख्याता कथयति, घोषादिषु उत्तरपदेषु पूर्वपदम् आद्युदात्तम् इति। उदाहरणानि द्वित्राणि दत्तानि सन्ति। अत्र के शब्दाः अन्तर्भवन्ति तदर्थं घोषादिगणपाठं सकृत् पठामः, गणपाठं कुर्मः। घोष, घट, कट, वल्लभ, ह्रद, बदरी, पिङ्गल, पिङ्गली, पिशङ्ग, माल, रक्ष, शाल, कूट, शाल्मली, अश्वत्थ, तण, शिल्पी, मुनि, पेक्षाका, इमानि तत्र शब्दस्वरूपाणि घोषादिगणे दृश्यन्ते।
दाक्षिघोषः, दाक्षिकटः, दाक्षिह्रदः। दाक्षेः घोषः अथवा दाक्षिणाङ्घोषः, दाक्षिणाङ्कटः, दाक्षिणाङ्ह्रदः इत्येवम् अत्र विग्रहः कर्तुं शक्यते प्रकृतसूत्रेण। नाम प्रकारान्तरेण यः कोऽपि स्वरः प्राप्तः भवति, स्वरान्तरं प्राप्तं भवति, तन्न भवति, परन्तु प्रकृते आदिरुदात्तः एव भवति। सर्वत्र दकारात् परतः आकारः उदात्तः, ततः अनुदात्तं पदमेकवर्ज्यम् उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इति शेषनिघातादिकं यथा पूर्वम् अवगन्तव्यं। व्याख्याता अत्र किं कथयति इति पश्यामः। अत्र निवसन्तः इति केचिदनुवर्तयन्ति, अपरे नानुवर्तयन्ति। तथा च दक्षिणाङ्घोषः निवासस्थानमित्यर्थे दक्षिणाघोषशब्दे आद्युदात्तत्वं न भवति, मतान्तरे तु भवति इति तत्र मतभेदः सूत्रार्थस्वीकारे वर्तते इति भावः। सम्यक्। अधुना अस्मिन् सूत्रे तावानेव विशेषः। अग्रिमं सूत्रं पश्यामः। अग्रे सूत्रं भवति, व्याख्याता इङ्गितं करोति छात्र्यादयः। मूले पश्यामश्चेत् छात्र्यादयशालायाम् इति। छात्रिः, छात्र्यादयः प्रथमाविभक्तेः बहुवचनान्तं भवति। शालायाम् इति सप्तमीविभक्तेः एकवचनान्तं च भवति। छात्रिः आदिः येषां ते छात्र्यादयः। आदिरुदात्तः इत्येतस्मात् अयमधिकारः अत्र सम्बध्यते। बहुव्रीहौ प्रकृत्या पूर्वपदम् इत्यतः पूर्वपदम् इति च अत्र लभ्यते। व्याख्याता कथयति, शालाशब्दे परे छात्र्यादयः आद्युदात्ताः स्युः इति। छात्र्यादिः कश्चन गणः वर्तते। छात्रीः आदिः येषान्तेति विग्रहः उक्तः खलु। के ते शब्दाः इति चेत् सूत्रकारस्य गणपाठं पश्यामश्चेत् छात्री, पेली, भाण्डी, व्याडी, आखण्डी, आघाटी, गोमी इत्येते शब्दाः छात्र्यादिगणे अन्तर्भवन्ति इत्यस्ति विषयः। तर्हि उदाहरणं छात्रिशाला, व्याडिशाला इत्येवं वर्तते। अतः शालाशब्दे परतः छात्री इति यः शब्दः वर्तते तस्य आदिरुदात्तः भवति। व्याडिशाला इत्यत्रापि आदिरुदात्तः भवति पूर्वपदस्य। ततः छकारात् परतः आकारः व्या इत्यत्र विद्यमानः च आकारः उदात्ततां भजते। ततः एतद् अनुदात्तं पदमेकवर्जम् इति उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इति एक शेषनिघातादिकं यथायथम् अत्र द्रष्टव्यम्। समीचीनम्। अग्रे किमुच्यते, यदा शालान्त इत्यादि मूले उक्तं खलु। यदापि शालान्तः समासः नपुंसकलिङ्गो भवति तदापि तत्पुरुषे शालायां नपुंसके इत्येतस्मात् पूर्वविप्रतिषेधेन अयमेव स्वरः छात्रिशालम्। किमुक्तं, यदापि शालान्तः समासः नपुंसकलिङ्गो भवति तदापि तत्पुरुषे शालायां नपुंसके इत्येतस्मात् पूर्वविप्रतिषेधेन अयमेव स्वरः तत्र भवति इति भावः। सम्यक्। तर्हि तत्र नाम विभाषासेनासुराच्छायाशालानिशानाम् तत्र छायाशब्दः पठितः खलु। अतः तत्र सेनादिषु शब्देषु परतः उत्तरपदेषु तत्र समासे विकल्पेन नपुंसकलिङ्गता भवति। अतः छात्रिशालं, व्याडिशालम् एवं रीत्या नपुंसकलिङ्गे अपि उदाहरणानि भवन्ति। तत्र तत्पुरुषे शालायां नपुंसके एतत् सूत्रम् अग्रे आगमिष्यति, अग्रे पठिष्यते। शाला शब्दान्ते तत्पुरुषे समासे नपुंसकलिङ्गे उत्तरपदमाद्युदात्तं भवति इति वक्ष्यते अग्रे। ब्राह्मणशालं, क्षत्रियशालम् इति सर्वं पठिष्यते। परन्तु अत्र तथा नास्ति। किमुच्यते,
यदा विशालान्तः समासः नपुंसकलिङ्गो भवति तदापि तत्पुरुषे शालाय नपुंसके इत्येतस्मात् पूर्वविप्रतिषेधेन अयमेव स्वरः। एवं खलु, यद्यपि परत्वात् विप्रतिषेधे परं कार्यम् इत्यनेन तत्पुरुषे नपुंसके तत्पुरुषे शालायां नपुंसके इति उत्तरपदस्वरः उत्तरपदस्वरेण भवितव्यं। तथापि प्रकृते अत्र नाम पूर्वपद पूर्वपदस्य आदिर्दात्तः एव भवति इति परशब्दस्य इष्टवाचकत्वात्, नाम विप्रतिषेधे परं कार्यम् इत्यत्र परशब्दस्य इष्टवाचकत्वात् प्रकृते पूर्वविप्रतिषेधाश्रयणात् इदं भवति। अतः छात्रिशालम् इत्यत्र पूर्वपदस्य आदिर्दात्तः एव भवति। ततः शेषनिघातादिकं पूर्वतः अवगन्तव्यं। व्याख्याता किं कथयति इति पश्यामः। विभाषासेनासुरा इत्यादिना शालान्तस्य तत्पुरुषस्य विभाषा नपुंसकत्वम् उक्तं। तत्र अस्यावकाशो यो नपुंसकलिङ्गो न भवति। तत्र अस्य अवकाशः किमपि विभाषा नपुंसकत्वं तत्र अस्यावकाशो यो नपुंसकलिङ्गो न भवति। छात्रिशाला इति तु नपुंसकलिङ्गाभावे, एवं खलु। तत्पुरुषे शालायाम् इत्यस्यावकाशः यश्छात्र्यादिपूर्वो न भवति। प्रभुशालं क्षत्रियशालं सम्यक्। यस्तु छात्र्यादिपूर्वपदो नपुंसकलिङ्गश्च तत्र एकदेशविकृतस्य अनन्यत्वाद् अयं प्राप्नोति तत्पुरुषे शालायाम् इत्ययञ्च। तत्र पूर्वप्रतिषेधात् अयमेव भवति इति वामनहरदत्तौ। तर्हि मूले यदुक्तं तदपि तद् वामनेन अपि च हरदत्तेन पूर्वमेव उक्तं वर्तते लक्ष्यानुरोधेन इति भावः। सम्यक्। नाम सूत्रद्वयस्यापि स्वकीयस्थले चारितार्थ्यं वर्तते। परन्तु अस्य सूत्रस्य सर्वाणि निमित्तानि सन्ति चेत् तर्हि तत्र अस्य एव पूर्वविप्रतिषेधत्वात् प्राप्तिः भवति, न तु तत्पुरुषे शालायां नपुंसके इत्येतस्य लक्ष्यानुरोधेन पूर्वविप्रतिषेधाश्रयणं क्रियते इति च वयं जानीमः एव। सः नास्ति विनूतनः विषयः अस्मत्कृते। समीचीनम्। इत्यस्ति कश्चन विशेषः अत्रत्यः अस्मिन् एतत् सूत्रे। अग्रिमं सूत्रम् अधुना वयं पठामः। तत्र अग्रिमसूत्रं प्रति इङ्गितं करोति व्याख्याता। प्रस्थे मूले पश्यामश्चेत् प्रस्थे वृद्धमकर्क्यादीनाम् इति भवति सूत्रम्। प्रस्थे इति षष्ठीविभक्तेः एकवचनान्तं भवति। क्षन्तव्यं, सप्तमीविभक्तेः एकवचनान्तं भवति। अवृद्धं प्रथमाविभक्तेः एकवचनान्तं भवति। अकर्क्यादीनां षष्ठीविभक्तेः बहुवचनान्तम् इदं भवति। कर्की आदिः येषान्ते कर्क्यादयः, न कर्क्यादयः अकर्क्यादयः, तेषाम् अकर्क्यादीनां बहुव्रीहिः भवति इत्यस्ति। अत्रापि कर्क्यादिः कश्चन गणः भवति। तत्र कर्की पाठभेदेन कर्की, ततः मग्नी, मकरी, कर्कन्धू, शमी, करीरी, करीर, कन्दुक, कुवल, कवल, बदरी इति एते केचन शब्दाः भवन्ति। सम्यक्। सूत्रस्य अर्थः कः? मूले कथयति प्रस्थाशब्दे, प्रस्थाशब्दः न पठितः खलु, प्रस्थशब्दः अस्ति, अतः लेखनदोषः वा सत्यं, किञ्चित् अतिरिक्तं लेखनं जातं वर्तते। प्रस्थशब्दे उत्तरपदे कर्क्यादिवर्जितम् अवृद्धं पूर्वपदम् आद्युदात्तं स्यात्। एवं खलु, प्रस्थशब्दः उत्तरपदत्वेनपेक्षितः। पूर्वपदं कीदृशमपेक्षितं? कर्क्यादिवर्जितमपेक्षितं, नाम कर्क्यादिगणे पठितं न स्यात्। गणः अधुनैव पठितः।
पुनः च तत् कर्क्यादिगणे अपठितं पुनः कीदृशं स्यात्? अवृद्धं स्यात्, नाम तस्य वृद्धसंज्ञा न स्यात्। पूर्वपदं यद् भवति तद् आद्युदात्ततां भजते। सम्यक्। व्याख्याता कथयति मालादीनां चेति वचनात् अवृद्धमिति छेदः। अग्रिमे सूत्रं वर्तते, तत्र वृद्धसंज्ञकाः वर्तन्ते। अतः प्रकृते अवृद्धम् इत्येव पदच्छेदः कर्तव्यः कस्य सूत्रस्य? नाम प्रस्थे वृद्धमकर्क्यादीनाम् इति नावगच्छन्तु। प्रस्थे अवृद्धमकर्क्यादीनाम् इत्येव अत्र पदच्छेदः कर्तव्यः इति व्याख्याता तत्र बुद्धौ भ्रमः न स्यात् इति स्पष्टतां कुर्वन्नस्ति। अथवा पाठभेद तत्र युक्तिम् अथवा नाम अवग्रहः क्वचित् नापि दृश्यते खलु। अतः तत्र केचन एवं चिन्तयेयुः प्रस्थे वृद्धमकर्क्यादीनां, परन्तु तथा नास्ति, प्रस्थे अवृद्धमकर्क्यादीनाम् इति अस्ति इति भावः, इति तस्य भावः। अग्रे कथयति कर्क्यादिप्रतिषेधस्तु नामधेयार्थः स्यात् वा नामधेयस्य वृद्धसंज्ञा वक्तव्या इति विकल्पेन वृद्धसंज्ञा तेन भवति। सम्यक्। उदाहरणं पश्यामः। इन्द्रप्रस्थः इत्यस्ति। प्रस्थशब्दः परतः वर्तते, पूर्वम् इन्द्र इति पूर्वपदम् इन्द्र इति वर्तते। अयञ्च तत्र कर्क्यादिगणे नास्ति, पुनश्च वृद्धसंज्ञकः नास्ति, वृद्धिर्यस्याचामादिस्तद्वृद्धं तन्नास्ति। सर्वाणि निमित्तानि यानि उपेक्षितानि तानि सर्वाणि वर्तन्ते। अतः प्रकृतसूत्रेण प्रस्थे वृद्धमकर्क्यादीनाम् इत्यनेन पूर्वपदस्य आदिरुदात्तता भवति। ततः अनुदात्तं पदमेकवर्जम्, उदात्तादनुदात्तस्य स्वरितः, स्वरितात् संहितायाम् अनुदात्तानाम् इति शेषनिघातादिकं यथा पूर्वम् अवगन्तव्यम्। दलकृत्यं प्रस्तौति। अवृद्धं किं दाक्षिप्रस्थः। एवं खलु। तर्हि प्रकृते प्रस्थशब्दः परतः वर्तते, परन्तु पूर्वं यद् वर्तते दाक्षि इति शब्दः तस्य वृद्धसंज्ञा वर्तते। वृद्धिर्यस्याचामादिस्तद्वृद्धम् इति कारणात् प्रकृते पूर्वपदस्य आदिरुदात्तः न भवति, परन्तु समासस्य इति समासान्तोदात्ततैव भवति। ततः यथा यथं शेषनिघातादिकम्। अकेति किम् अकर्क्यादीनाम् इति पठितं खलु। एवं खलु। तत्र वस्तुतः प्रथमः शब्दः गणे कर्की इति भवति। अतः अकर्क्यादीनाम् इति यदुक्तं तत्र अक इति एकदेशं गृहीत्वा दलकृत्यम् उपस्थापयति। अकेति किं कर्की प्रस्थः। सम्यक्। तद् व्याख्याता कथयति अकर्क्यादीनां किमित्यर्थः। तर्हि प्रकृते प्रस्थशब्दः परतः वर्तते, परन्तु कर्की इति पदं पूर्वपदत्वेन अस्ति। तस्य अकर्क्यादीनाम् इति पर्युदासात् नाम निषेधद्वारा प्रकृते पूर्वपदस्य आदिरुदात्तता न भवति, परन्तु समासस्य इति अन्तोदात्ततैव भवति। एवं मकरी प्रस्थः इत्यत्रापि मकरी इति पूर्वपदं यद् वर्तते तद् कर्क्यादिगणे पठितं वर्तते, तथापि प्रकृते पूर्वपदस्य आदिरुदात्तः न भवति, परन्तु समासस्य इति अन्तोदात्तता एव भवति इति भावः। समीचीनम्। एतावान् विशेषः अस्मिन् सूत्रे भवति। अग्रिमं सूत्रमधुना पठामः। व्याख्याता अग्रिमसूत्रं प्रति इङ्गितं करोति। माला इति मूले पश्यामश्चेत् मालादीनां च इति तत्र सूत्रं भवति। मालादीनाम् इति षष्ठीविभक्तेः बहुवचनान्तं भवति। च इति अव्ययपदं भवति। प्रस्थे वृद्धमकर्क्यादीनाम् इत्यतः प्रस्थे इत्यनुवर्तते। आदिरुदात्तः इति अधिकारः अत्र सम्पद्यते। बहुव्रीहुः प्रकृत्या पूर्वपदम् इत्यतः पूर्वपदम् इति च अनुवर्तते। ततः तत्र मूले उच्यते वृद्धार्थमिदं। प्रस्थशब्दे परतः पूर्वं परिगणितानामेव तत्र वृद्धसंज्ञकानां
आदिरुदात्तता यथा स्यात् तदर्थमिदं वचनं तदर्थमिदं सूत्रं क्रियते इति भावः। सम्यक्। प्रस्थे परे मालादीनाम् आदिरुदात्तः स्यात् इति सूत्रस्य अर्थः उच्यते। तर्हि उदाहरणद्वयं मूले प्रदत्तं वर्तते, परन्तु वयं एतद् प्रस्थादि क्षन्तव्यं मालादिगणं पठामः। माला, शाला, शोण, द्राक्षा, स्राक्षा, क्षामा, काञ्ची, एका, कामा, दिवोदासा, वध्यश्वा, एते शब्दाः अत्र पठिताः वर्तन्ते। तत्र मालाप्रस्थः इति उदाह्रियते। अत्र प्रस्थशब्दः उत्तरपदत्वेन अस्ति, पूर्वपदं माला इति वर्तते, तस्य वृद्धसंज्ञा वर्तते, अतः मालादीनाम् इत्यनेन आद्युदात्तता। पूर्वपदस्य आदिः उदात्तः भवति, ततः अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितात् संहितायाम् अनुदात्तानाम् इति शेषनिघातादिकं यथा पूर्वम् अवगन्तव्यं। शोणाप्रस्थः इत्यत्रापि तथैव प्रस्थशब्दः प्रतः वर्तते, ततः पूर्वं शोण इति वृद्धसंज्ञकः वर्तते। शोणाप्रस्थः इत्यत्र किमुक्तं मालादीनाञ्च एवमेव। प्रकृते तु वृद्धार्थमिदमित्युक्तं खलु, अतः सत्यं तत्र कथं वृद्धसंज्ञा भवति इति व्याख्याता कथयति। एङ् प्राचान्देशे इति शोणाशब्दस्य वृद्धत्वं शोणप्रस्थितिः नास्ति, शोणाप्रस्थितिः अस्ति। व्याख्यायां तत्र शोणा इति कर्तव्यम्। अतः वृद्धसंज्ञा तत्र एङ् प्राचान्देशे इत्यनेन भवति इति कृत्वा तत्र पूर्वपदस्य आदिः उदात्तः भवति, ततः अनुदात्तं पदमेकवर्जमिति शेषनिघातः, उदात्तादनुदात्तस्य स्वरितः इति स्वरितात् संहितायाम् अनुदात्तानाम् इति एकश्रुतिः च भवति इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते। इदानीम् अग्रिमं सूत्रं पठामः। मूले सूत्रं दृश्यते, अमहन्नगरे नुदीचाम् इति अस्ति। तत्र किम् अमहन्नवन्नगरे सूत्रमेव अस्ति, अमहन्नवन्नगरे नुदीचाम् इति। तर्हि प्रकृते पदच्छेदं पश्यामः। अमहन्नवम् इति प्रथमाविभक्तेः एकवचनान्तं भवति, नगरे सप्तमीविभक्तेः एकवचनान्तं भवति, अनुदीचाम् इति षष्ठीविभक्तेः बहुवचनान्तं पदं भवति। कथं विग्रहः? महत् च नवञ्च समाहारद्वन्द्वः भवति। महन्नवं न महन्नवम् अमहन्नवं नैतत्पुरुषसमासः, समाहारद्वन्द्वगर्भनैतत्पुरुषसमासो भवति। सम्यक् एवं किल। न उदञ्चः अनुदञ्चः तेषाम् अनुदीचाम् इति एवं विग्रहः कर्तव्यः। तत्र सूत्रस्य अर्थः द्रष्टव्यः। नगरे परे महन्नवं वर्जितं, महन्नवं वर्जितं, महन्नवं वर्जितमिति कथयति, महन्नववर्जितमिति वक्तव्यं। नगरे परे महन्नववर्जितम् एवं किल। पूर्वपदम् आद्युदात्तं स्यात्, उदीचान्न औतराहः औदीच्यः। उदीचां यदि न भवति तर्हि सम्यक्। तर्हि उदाहरणं पश्यामः, व्याख्याता किं कथयति तदपि पश्यामः। महन्नवन् वर्जितं पूर्वपदं महद्वर्जितं नववर्जितं चेति, एतेन अपि महन्नवन् न इत्येतस्य निवेशः कुतः कृतः इति द्रष्टव्यं। यथा नवशब्दः खलु, सः च सङ्ख्यावाचकः तु नास्ति किल, सः तु
नूतनार्थे प्रयुक्तः वर्तते इति चिन्तयामि। पश्यामः। महद्वर्जितं नववर्जितं चेति प्रत्येकं सम्बन्धः वर्जितशब्दस्य। तर्हि सूत्रार्थः तु अवगतः। नाम नगरे परे महन्नववर्जितं पूर्वमाद्युदात्तं स्यात्। तर्हि ब्रह्मनगरम् इत्यस्ति। तर्हि पश्यन्तु, पूर्वपदमत्र यद् वर्तते तद् महन् वर्जितं वर्तते। नाम महत् नास्ति, नव इत्यपि नास्ति। सम्यक्। ततश्च अपि च नगरशब्दः परतः अस्ति एव, अतः समासान्तोदात्तस्वरः अथवा स्वरान्तरं किमपि प्राप्तं भवति तन्न भवति, पूर्वपदस्य आदिरुदात्तः एव भवति। ततः अनुदात्तं पदमेकवर्जम्, उदात्तादनुदात्तस्य स्वरितः, स्वरितासंहितायाम् अनुदात्तानाम् इति व्यवस्था द्रष्टव्या। सम्यक्। ततः कथयति अमेति किं नाम अमहन्नवम् इति कुतः उक्तम्? महानगरं नवनगरं। सम्यक्। कथयति व्याख्याता महानगरमिति आन् महतः समानाधिकरणमिति महतः आत्वे कृते अवर्णान्तत्वाद् अस्ति प्राप्तिः इति। परन्तु अवर्णान्तत्वात् प्राप्तिः केन इति नोक्तवान्। एवं खलु? नागेशः तु गणपाठमपि पठति। अस्तु कथञ्चित् वा प्राप्तिः, परन्तु महति शब्दः पूर्वदत्वेन अस्ति खलु, अतः प्रकृते नाम समासान्तोदात्तता न भवति, परन्तु पूर्वपदप्रकृतिस्वरः क्षन्तव्यः। पूर्वपदस्य आदिरुदात्तः न भवति, परन्तु समासान्तोदात्तता एव भवति इति भावः। एवमेव नवनगरम्, अत्रापि नगरशब्दः परतः वर्तते, परन्तु तत्र नव इति शब्दः पूर्वं वर्तते। अतः प्रकृते अमहन्नवम् इति परिदासात् इति निषेधकारणात् प्रकृते पूर्वपदस्य आदिरुदात्तः न भवति, परन्तु समासस्य इति अन्तोदात्ततैव भवति। अग्रे कथयति अनुदीचाङ्किं कार्तिकनगरं। सम्यक्। अत्र नगरशब्दः परतः वर्तते। पूर्वं महद्भिन्नः नवभिन्नः च कार्तिकशब्दः अस्ति एव, तथापि प्रकृते पूर्वपदस्य आदिरुदात्तः न भवति। यतः तत्र उक्तं यत् पूर्वपदस्य आदिरुदात्तत्वं तद् नाम अनुदीचामेव भवति। उदीचां तु यदि तर्हि तु न भवति। कार्तिकनगर इति उदीचां सन्दर्भे अयं प्रयोगः वर्तते, औदीच्यानां सन्दर्भे अयं प्रयोगः वर्तते इति कृत्वा प्रकृते पूर्वपदस्य आदिरुदात्तः न भवति, परन्तु समासस्य इति अन्तोदात्ततैव भवति इति भावः। समीचीनम्। इति अस्ति अत्र कश्चन विशेषः। सम्यक्। व्याख्याताग्रे किं कथयति? नवार्ममिति। तद् कुत्र? तद् अग्रिमे सूत्रे प्रायः सत्यं तत्र चर्च्यते। अग्रिमं सूत्रं वयमिदानीम् आरभामहे। अर्मे चावरणं द्व्यच् त्र्यच् इत्यस्ति। अर्मे इति सप्तमी विभक्तेः एकवचनान्तं भवति। ततश्च च इति अव्ययपदं भवति। अवर्णम् इति प्रथमान्तं भवति। द्व्यच् प्रथमान्तं, त्र्यच् प्रथमान्तं। द्वौ अचौ यस्मिन् सः द्व्यच्, त्रयः अचः यस्मिन् सः त्र्यच्। एवं खलु? अ चैतत् वर्णञ्च अवर्णम् इत्येवं, न तु न वर्णम् अवर्णमिति। एवं खलु? व्याख्यातुः गतपङ्क्तिः आसीत् खलु, आन्महतः समानाधिकरणे इति महता आत्वे कृते अवर्णान्तत्वाद् अस्ति प्राप्तिः। तर्हि अग्रिमसूत्रद्वारा प्राप्तिः अस्ति वा इति द्रष्टव्यं। यथा अवर्णप्रसङ्गः लब्धः, एतत् सूत्रम् एतावता न पठितमासीत् खलु, अतः अस्तु भवतु नाम। तर्हि प्रकृते किं किम् अनुवर्तते इति विचारणीयम्। अत्र
तदेव गतसूत्रमधुनैव पठितं खलु। अमहन्नवन्नगरे नुदीचाम् इत्यतः तदेव अमहन्नवम् इति अनुवर्तते। आदिः आदिरुदात्तः इति अधिकारः सम्बध्यते बहुव्रीहौ प्रकृत्या पूर्वपदमित्यतः पूर्वपदमिति च अत्र लभ्यते। सम्यक्। तत्र सूत्रार्थः द्रष्टव्यः। अर्मे परे द्व्यच् नाम अर्मशब्दः परतः अपेक्षितः। एवं किल, अर्मे इति सप्तमी अस्ति खलु। द्व्यच् पूर्वं पूर्वपदं तत्र द्व्यच्कं भवेत्, त्र्यच्कं वा भवेत्। सम्यक्। अवर्णान्तम् अवर्णान्तता च तस्य अपेक्षिता। आद्युदात्तम् इति। सम्यक्। तर्हि एतेन गतसूत्रे प्राप्तिः न भवति खलु। कुत्र क्व चर्चितवान् एषः व्याख्याता महानगरमित्यत्र नाम आन्महत इति महत आत्वे कृते अवर्णान्तत्वात् अस्ति प्राप्तिः। अवर्णान्तत्वात् प्राप्तिः अस्ति, परन्तु कस्य अस्ति? अत्र तु अर्मशब्दः परतः अपेक्षितः। सम्यक्। क्व महानगर इत्यत्र तत्र नगरशब्दः परतः वर्तते, अतः विध्यन्तरं किमपि प्राप्तं वा इति अग्रिमाणि सूत्राणि दृष्ट्वैव तस्याः पङ्क्तेः पूर्णतया रहस्यविमोचनं भविष्यति। भवतु नाम। एवं तर्हि सूत्रार्थः दृष्टः खलु। उदाहरणं पश्यामः। उदाहरणमस्ति गुप्तार्मं। सम्यक्। अत्र पूर्वपदं गुप्ता द्व्यच्कम् अस्ति, अकारान्ततां भजते। परतः अर्म इति शब्दोऽपि वर्तते। गुप्तं च तदर्मं च एवमत्र विग्रहः कर्तुं शक्यते। अतः प्रकृते तदेव पूर्वपदस्य आदिरुदात्तता भवति। ततश्च अनुदात्तं पदमेकवर्जम् उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इति इमे विषयाः अत्र यथायथं प्रवर्तन्ते। कुक्कुटार्मं त्र्यच्कपूर्वपदस्य उदाहरणमिदम्। अर्मशब्दः परतः वर्तते, कुक्कुट इति पूर्वतः त्र्यच्कः वर्तते, अकारान्तताञ्च भजते। अतः समासान्तोदात्ततादिकं न भवति, परन्तु पूर्वपदस्य आदिरुदात्तः भवति। अतः कु इत्यत्र विद्यमानः उकारः उदात्तः, ततः शेषनिघातः, ततः उदात्तादनुदात्तस्य स्वरितः स्वरितासंहितायाम् अनुदात्तानाम् इति एकश्रुतिश्च। ततः कथयति अवर्णं किं बृहदर्मम्। अत्र पूर्वपदं बृहद् अस्ति, द्व्यच्कम् एव, परन्तु अवर्णान्ततान् न भजते। अत्र तु दकारान्तता बृहत् शब्दस्य वर्तते, अतः पूर्वपदस्य आदिरुदात्तः न भवति, परन्तु समासस्य इति अन्तोदात्ततैव भवति इति भावः। एवं खलु। ततः द्व्यच् त्र्यच् किं कपिञ्जलार्मम् इति अस्ति। सम्यक्। कपिञ्जल इति द्व्यच्कम् अपि नास्ति, त्र्यच्कमपि नास्ति, चतुरच्कं वर्तते, चतुरच् वर्तते। अतः यतः कपिञ्जला ल इति अर्मशब्दस्तु परतः वर्तते, परन्तु प्रकृते चत्वारः अचः वर्तन्ते इति कृत्वा पूर्वपदस्य आदिरुदात्तः न भवति, परन्तु समासस्य इति अन्तोदात्ततैव अवगन्तव्या। अग्रे कथयति व्याख्याता नवार्ममिति। नवशब्दः प्रत्यग्रवचनोकारान्तः इति। प्रत्यग्र इति कथयति वा? प्रत्यग्रवचनः। तत्र मूले उक्तं खलु, आदौ किं मूले कः विचारः आरब्धः? अमहन्नवन्नित्येव, नाम गतसूत्रात् तदनुवर्तते एव। नाम पूर्वपदं महत् इति न स्यात्, नव इति वा न स्यात्। सम्यक्। अतः तत्र महार्मं नवार्मं। सम्यक्। महार्मं नवार्मम् इत्यत्र तु ज्ञायते, नाम अवर्णान्तता वर्तते आत्मं विधाय, अतः अर्मशब्दे परतः प्रकृतसूत्रेण आदिरुदात्तः प्राप्तः भवति, परन्तु गतसूत्रात् अमहन्नवम् इति अत्र स्वीक्रियते इति कृत्वा महत् नव इति उत्तरपदयोः पूर्वपदयोः सतोः अत्र आदिरुदात्तः न भवति इति। परन्तु व्याख्यात्रा पूर्वमेदुक्तं किम्?
आन् महतः समानादिगणति महतः आत्मकृते अवर्णान्तत्वादस्ति प्राप्तिः। अवर्णान्तत्वात् प्राप्तिः कथमस्ति? यतः अर्मशब्दः परतः नास्ति खलु, क्व महानगरी इत्यत्र। अतः पठिष्यमाणैः सूत्रैः क्वचित् तत्र अवर्णप्रसङ्गे सति प्राप्तिः स्यादिति सः भिन्नः विषयः। अन्यथा पङ्क्तिः, गतपङ्क्तिः चिन्तनीया इति चिन्तयामि। अग्रिमे किम् उक्तवान्? नवशब्दः प्रत्यग्रवचनः अकारान्तः, प्रत्यग्रार्थे प्रयुज्यते, अकारान्तः वर्तते इति कथयति। अतः प्रकृते नाम पूर्वस्य आदुदात्तः न भवति, परन्तु समासस्य इति अन्तोदात्तैव भवति इति भावः इति अस्ति विशेषः। अग्रिमसूत्रस्य तु व्याख्याविचारमादाय चर्चामारभते ग्रन्थकारः। सूत्रार्थं विचार्य सूत्रार्थमादाय अपि न, परन्तु मद्राश्मग्रहणं सङ्घातविगृहीतार्थमिति अग्रे वक्ष्यते, ततः आरभ्य विचारयति व्याख्याता। वयं तावत् अग्रिमस्य सूत्रस्य पठनं कुर्मः, तस्य पदच्छेदादिपुरस्सरं यथा पूर्वं पश्यन्तः आगच्छामः। सूत्रं भवति मूले न भूताधिकसञ्जीवमद्राश्मकज्जलम् एतत्। अत्र प्रथमं पदं भवति न इति अव्ययं भवति। ततः भूताधिकसञ्जीवमद्राश्मकज्जलम् इति प्रथमाविभक्तेः एकवचनान्तं भवति, नपुंसकलिङ्गस्थं च। सम्यक्। अर्मे चावरणं द्विचित्रिच् इत्यतः अर्मे इत्यनुवर्तते। आदुर्दात्तः इति अधिकारः अत्र सम्बध्यते। ततश्च तत्र नाम विग्रहः ज्ञेयः। द्वितीयं पदं प्रथमविभक्तेः एकवचनान्तम् उक्तं खलु, समाहारद्वन्द्वः तत्र वर्तते। एवं खलु, केषां भूत अधिक सञ्जीव मद्र अश्मन् कज्जल एतेषाम् अत्र समाहारद्वन्द्वः भवति। कः अर्थः? अर्मे परे नैतान्याद्युदात्तानि, एवं खलु। अर्मे चावरणं द्विचित्रचित्तेन आद्युदात्तता प्राप्ता तस्याः अयं निषेधः। सम्यक्। तर्हि समासान्तोदात्तस्वरः अथवा यथायथं स्वरान्तरं यत्किमपि प्राप्तं भवति तदेव भवति, परन्तु पूर्वपदस्य आदिरुदात्तः तु न भवति इति भावः। उदाहरणानि क्रमशः पश्यामः। भूतार्मं, भूतं चैतत् अर्मं च। तर्हि गतसूत्रस्य सर्वाणि निमित्तानि प्रकृते वर्तन्ते। कस्य? अर्मे चावरणं द्विचित्रिच्, अर्मे चावरणं द्विचित्रिच्। तथापि प्रकृते आदुदात्तः न भवति, न भूताधिक इत्यादि निषेधकारणात्, अपि तु समासान्तोदात्त एव भवति। ततः शेषनिघातः। अनुदात्ताः सर्वे सम्पद्यन्ते अन्तिमं स्वरं त्यक्त्वा। अधिकशब्दे परतः अधिकार्मम्, अत्रापि तथैव गतसूत्रेण पूर्वपदस्य नाम त्र्यच्कः अस्ति अधिकशब्दः इति कृत्वा पूर्वपदस्य आदुदात्तः प्राप्तः, परन्तु सः न भवति, न भूताधिक इति निषेधकारणात्। अतः समासस्य इति अन्तोदात्ततैव भवति इति भावः। सञ्जीवार्मं, सञ्जीव इति शब्दः अस्ति खलु मूले, सञ्जीवं चैतदर्मं च इति। अतः प्रकृते अपि आदुदात्तता प्राप्ता, परन्तु सा न भवति, समासस्य इति अन्तोदात्ततैव भवति इति त्रीणि उदाहरणानि दृष्टानि। अग्रे अश्माग्रहणं कुतः वर्तते तस्मिन् विषये अत्र पठिष्यते, किञ्च वार्तिकमपि अग्रे एकम् अस्ति। अतः
तत्सर्वम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावदत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुत्तीः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिर्हरदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरान्। एवञ्च समासस्वरप्रकरणस्यास्य अस्माकं क्रमे एषः 13 पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।